नव्यं युगं नवीनो देशो, नव्यं युगं नवीनो देशो, वार्तागताखिला प्राचीना, वार्तागता अखिला प्राचीना, लोके अधुना वयं स्वाधीना, लोके अधुना वयं स्वाधीना, तिमिरो गतः प्रकाशो जाता, तिमिरो गतः प्रकाशो जाता, लोके अधुना वयं स्वाधीना, लोके अधुना वयं स्वाधीना। नमो नमः महोदय। धन्यवादः। कश्चित् अवशिष्टः अस्ति यस्य इच्छा अस्ति गातुं सापि गातुं शक्नोति। यतोहि पूर्वं नियमः न सूचितः आसीत्, मनसि एवं न भवेत् यदहम् इच्छन्ती आसम् अथवा इच्छा मम आसीत् अहं न गीतवती। किरण महोदय कारयामि, द्वे एव स्तः। आं महोदय, धन्यवादः। रम्या रम्या संस्कृतभाषा, रम्या रम्या संस्कृतभाषा, ख्याता इयं धरातले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। रम्या रम्या संस्कृतभाषा, रम्या रम्या संस्कृतभाषा, ख्याता इयं धरातले, पठितायै स्नाता गङ्गाजले। देशे देशे अस्या महिमा, देशे देशे अस्या महिमा, श्रुतः किं न त्वया हले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। चत्वारः वेदा अस्या पूता, चत्वारः वेदा अस्या पूता, वेदा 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 अस्या पूता, गुञ्जति मन्त्रा भूमण्डले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। देव्या काल्या आसीत् दासः, देव्या काल्या आसीत् दासः, गुरुः आसीत् सः कपिकुले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। उत्तमास्य योगविद्या, उत्तमास्य योगविद्या, उत्तमा योगस्य विद्या, ख्यातौ अश्विनी कुमारौ यथा शल्ये, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। बहवः श्लोका अस्यां नीते, बहवः श्लोका अस्यां नीते, श्लोका श्लोका नीते, भवशतात् सततं वक्रो कुटिले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। भिन्ना भिन्ना अस्यां शिक्षा, भिन्ना भिन्ना अस्यां शिक्षा, भिन्ना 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 अस्यां शिक्षा, यथा काश्यप उपदेशः शाकुन्तले, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले। सेविका डॉक्टर श्वेता महोदयन जय भगवान, सेविका सेविका डॉक्टर श्वेता महोदयन जय भगवान, वसति अधुना सह आजमगढ़े, पठितायै स्नाता गङ्गाजले, पठितायै स्नाता गङ्गाजले।
रम्या रम्या संस्कृत भाषा, रम्या रम्या संस्कृत भाषा, ख्याता इयं धरातले, पठितायै स्नाता गंगाजले, पठितायै स्नाता गंगाजले। धन्यवाद महोदय। रूपचंद्र महोदय। हाँ महोदय, धन्यवाद। मृदपि च चन्दनमस्मिन् देशे, ग्रामो ग्रामा सिद्धवनम्, यत्र च बाला देवी स्वरूपा, बाला सर्वे श्रीरामा, यत्र च बाला देवी स्वरूपा, बाला सर्वे श्रीरामा। हरिमन्दिरमिदमखिल शरीरं, हरिमन्दिरमदमखिल शरीरं, धनशक्ति जनसेवायै, यत्र च क्रीडायै बलराजा, धेनुर्माता परमशिवा, धेनुर्माता परमशिवा। नित्यं प्राथा शिवगुणगानम्, नित्यं प्राथा शिवगुणगानं, दीपनुति कुलशत्रुपरा, यत्र च बाला देवी स्वरूपा, बाला सर्वे श्रीरामा, बाला सर्वे श्रीरामा। अस्तु महोदय। उत्तमं। भवन्तः सर्वे बहु ऊर्जान्विताः सन्ति। भवतां संख्यां दृष्ट्वा, एतत् भवन्तः प्रतिभागं कुर्वन्ति एतत् दृष्ट्वा अहं तु एतावत् चिन्तितवती अपि न, तथापि हर्षस्य विषये भवन्तः प्रतिभागं कुर्वन्ति। अग्रिमा प्रतियोगिता अस्ति आशुभाषणं। भवत्सु ये केपि आशुभाषणे प्रतिभागं ग्रहीतुम् इच्छन्ति कृपया ते हस्तम् उत्तोलयन्तु शीघ्रम्। आशुभाषणं। मैडम जी, गायन के लिए मेरा नाम न भूला। अस्तु, वदामि, भवती अपि गायतु। आशुभाषणं। विजय महोदय आशुभाषणं करिष्यति? हाँ, मैं करिष्यामि। करोतु आशुभाषणं। दम्भेन लोभेन भिया ह्रिया वा, प्रायो विनीतो जनमेष सर्वः, वैराग्यदस्ता हृदयं विनीतं, नरं वरं दुर्लभमेव मन्ये। अर्थात सर्वे जन अन्यजनस्य समीपं श्रेष्ठं प्रकटयितुम् इच्छति। सर्व दम्भेन लोभेन भयेन लज्जया। चलचित्रम् उद्घाटयतु। सर्वजनः अन्यजनस्य समीपं श्रेष्ठं प्रकटयितुम् इच्छति। सर्वदम्भेन लोभेन भयेन लज्जया पूरितं सन्ति। सः तस्य शीलम् अन्यजन दर्शयितुं न इच्छति। अतः स अतिविनम्रता प्रकटयति। अन्यस्य समीपं श्रेष्ठं प्रकटयितुम् इच्छति। जनः तस्य दम्भं लोभं भयं ह्रिया न विनम्रता आच्छादितुं कर्तुं श्रेष्ठ प्रकटयितुम् इच्छति। अहं मन्ये वैराग्यस्य कारणम् आहृदयं विनीतं पश्यतु जन दुर्लभं सन्ति, विनम्रता हृदयात् भवन्ति। उत्तमम्। अग्रिम नाम अस्ति श्यामला देशमुख। नमो नमः। सर्वसमस्या समाधाने संस्कृतं परमौषधम् इति विषये अहं वदामि।
संस्कृत भाषा न केवलं वाणी महोदय, अपितु समग्र महोदय चलचित्रम् उद्घाटयतु, चलचित्रम्। आम् आम् संस्कृत भाषा न केवलं वाणी अपितु समग्र जीवन मार्गदर्शिका इति कथयितुं शक्यते, यत्र विज्ञानं दर्शनं कला संस्काराः च एकत्र मिलित्वा मानवानां सर्वविध समस्याः निवारयन्ति, तत्र संस्कृतमेव परमौषधम् इति ख्यातम्। यतः संस्कृत भाषा केवलं भाषारूपेण न स्थिता अस्ति, अपितु त्रस्यां वेदाः, उपनिषत्सु, स्मृतिषु, पुराणेषु, दर्शनेषु, आयुर्वेद, अर्थशास्त्रे, नाट्यशास्त्रे च सर्वेषां मानवानां भौतिक आध्यात्मिक जीवनस्य मार्गदर्शनं दत्तम् अस्ति। आध्यात्मिक समस्या निवारणं वेदान्ते मोक्षमार्गः, भगवद्गीतायां धर्म अधर्म विवेकः, योगशास्त्रे चित्तशुद्धे उपायाः प्रतिपादिता। सामाजिक समस्या निवारणं मनुस्मृतिः, महाभारतं, रामायणं च समाजस्य संगठनाय, न्यायाय, नेतृत्वाय च नीतिपाठान् ददाति। शारीरिक मानसिक समस्या निवारणं आयुर्वेदे शरीर स्वास्थ्यस्य रहस्यानि, योगसूत्रेषु मानसिक शान्ते साधनानि च विशृण्वन्ति। आर्थिक राजनीतिक समस्या निवारणं कौटिल्यार्थशास्त्रे अर्थव्यवस्थायाः, राजधर्मस्य सुरक्षा नीते च गूढतत्त्वानि उपलब्धानि। सांस्कृतिक नैतिक समस्या निवारणं नाट्यशास्त्रं, काव्यशास्त्रं, काव्यानि च मानवानां हृदयशुद्धेय, रसास्वादाय, सद्गुण विकासाय च सहायकानि। सर्वेषां समस्यानां समाधानं न संशयं, संस्कृतं परमौषधं, शाश्वतं सुखं, सुखदं शिवम्। धन्यवाद महोदय। धन्यवादः। अग्रिमक्रमे कुमार शिवानंद महोदयम् आह्वयामि। इदानीं भाषिक प्रतियोगिता। नमो नमः महोदय। न अत्र गणित मया उक्तमासीत् स्वतन्त्रता संग्रामे संस्कृतज्ञानाम् अथवा संस्कृतस्य योगदानं तदेव मया दत्तं महोदय। तो तेषां संस्कृते इदानीं ये यावन्तः सन्ति नमो नमः महोदय। अनसूया क्षमा शांतिः, संतोषः प्रियवादिता, काम क्रोध परित्याग, शिष्टाचार विनर्शनम्। अनसूया गुणेषु दोषारोपो नाम भव, क्षमा शांति संतोष प्रियवादिता, काम क्रोध परित्याग च शिष्टाचार निदर्शनम् उच्यते। कुसुमस्तबकस्येव द्वे गति स्तो मनस्विनाम्, मूर्धनि वा सर्वलोकस्य विषयर्थे वने अथवा प्रशस्त मनोयुक्तानां पुष्पगुच्छस्येव द्वे सति यस्तः सर्वलोकस्य शिरसि वा तिष्ठति अथवा वने क्षीयते। आत्मनो मुखदोषेण बन्ध्यते सुखसारिका, बकास्तत्र न बन्ध्यते मौनं सर्वार्थ साधनम्। सुखसारिका आत्मनो मुखदोषेण बन्ध्यते, बका तत्र न बन्ध्यते मौनं सर्वार्थ साधनं वर्तते। स जीवति गुणाः यस्य धर्मो यस्य च जीवति, गुणधर्म विहीनस्य जीवनं निष्प्रयोजनम्। तस्यैव जीवनं सार्थकम् अस्ति, यतः गुणधर्मान् पालयति। गुणविहीनस्य धर्मविहीनस्य जीवनं निरर्थकम् अस्ति। अविचारेण यत् कर्म कृतं तन्मर्म कृन्तनम्।
प्रसहय सीताहरणाद पीता रावणाश्रयः अविचारेण यत्कर्म कृतं तत् मर्म कृन्तनं मर्मघाती न भवति। रावण संपत्तस्य बलः प्रयुज्य सीताहरणाद अतीता नष्टाः। धन्यवादः। उत्तमं। दीपक कुमार, इदानीं पुनः दीपक कुमार। अस्तु रूपचन्द्र महोदय, इदानीम् अत्र भवान् प्रतिभागं न करिष्यति, यतोहि द्वयत्र भवान् प्रतिभागं कृतवान्। दीपक कुमार महोदय। अस्तु, भाषण प्रतियोगितान्तरे संस्कृतं सरला भाषा दूरैव हि संस्कृतं शिक्षा मात्रे समा भाषा संस्कृताय नमः। सम्माननीय मुख्य अतिथि महोदय, स्मरणीय आचार्यः गुरुवर्यः, मित्राणि सर्वेभ्यो नमो नमः। अहं दीपक कुमारः अस्मि। बिहार प्रान्तस्य पश्चिमे चम्पारण्याम् इति जनपदे निवसामि। इदानीम् अहं स्नातक द्वितीये खण्डे संस्कृतविषयं स्वीकृत्य बिहार विश्वविद्यालये पठामि। सर्वप्रथमं भवद्भ्यः सर्वेभ्यः कृष्ण जन्माष्टमीभ्यः हार्दिक शुभकामनाः। अहं सर्वसमस्या समाधाने संस्कृतं परमौषधम् इति विषयं स्वीकृत्य किञ्चित् वदामि। जीवने समस्यानां संख्या अधिका अस्ति। इदानीं भारतवर्षे श्रेष्ठं शिक्षा संस्थानं तु अस्ति, परन्तु तत्र नामाङ्कनानन्तरं पठनं द्रव्याभावे कठिनं भवति। अहं छात्रः अस्मि। पश्यामि यत् संस्कृतस्य पठन पाठनं संस्कृत माध्यमेन सम्यक् रूपेण न भवति। अतः भाषणे काठिन्यं भवति, श्लोकानाम् उच्चारणे काठिन्यं भवति। संस्कृत भारती द्वारा संचालिते संभाषण वर्गे पठित्वा अहं गौरवम् अनुभवामि। संस्कृत पठनेन साहाय्यं मिलति। सम्प्रति पश्यामि यत् अस्माकं संस्कारः अधोगामी अस्ति। अनेन अस्माकं संस्कृते रुग्णाः भविष्यन्ति। संस्कृत ग्रन्थेषु संस्कारवर्धनशीलाः उपदेशाः सन्ति, यथा सत्यं वद, धर्मं चरः। सामाजिक समरसतायाः उपदेशाः सन्ति, यथा समानो मन्त्रः समिति समाने। संस्कृते विश्वबन्धुत्वस्य भावना वर्णिताः अस्ति, यथा अयं निजः परो वेति गणना लघु चेताम् उदार चैतन्यानन्तु वसुधैव कुटुम्बकम्। संस्कृत ग्रन्थेषु लोकमङ्गलस्य कामना उद्घोषिता अस्ति, यथा सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। यदि वयं संस्कृतं पठामः चेत् उपदेशान् पठामः। मातृवत् अस्माकं संस्कारः समुन्नतः भविष्यति। अस्माकं देशस्य विशाला संस्कृतिः सुरक्षिता भविष्यति। अस्माकं राष्ट्रस्य गौरवं श्रेष्ठं भविष्यति। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा अस्माकं संस्कृतिः सुरक्षिता भविष्यति। अध्यात्म क्षेत्रे वेदानां ज्ञानं सर्वोत्तमम् अस्ति। चिकित्सा क्षेत्रे चरकादि मुनीनां ग्रन्थाः स्मरणीयाः अस्ति। कपिल कर्णादि मुनीनाम् अनुवादः विज्ञानस्य क्षेत्रे सुप्रसिद्धम् अस्ति। विमान निर्माण क्षेत्रे अस्माकं विमानशास्त्रं स्मरणीयम् अस्ति। राजनीति अर्थनीति क्षेत्रे कामोन्देकीय नीतिसारः, चाणक्यस्य अर्थशास्त्रं, नीति चाणक्य नीति इत्यादयः सुप्रसिद्धाः ग्रन्थाः सन्ति। प्रस्थानत्रयी मध्ये गीतायाः गीतं सर्वे गायन्ति। अस्माकं संस्कृत संगणस्य अपि प्रथमा भाषा अस्ति इति विश्वस्य वैज्ञानिकाः उद्घोषयन्ति। यदि वयं संस्कृतं पठामः
चेत् सर्वेषु क्षेत्रेषु अस्माकं विकासः शीघ्रं भविष्यति, सर्वासां समस्यानां समाधानं भविष्यति। संस्कृतं मातृसमा भाषा अस्ति, अतः काश्चिदपि माता स्वपुत्रं बुभुक्षितं न पश्यति। एतदर्थं धनस्य उपायो अपि भविष्यति, सर्वकारस्य सेवा अपि मिलिष्यति। संस्कृतविषयं स्वीकृत्य IAS IPS परीक्षायां छात्राः सम्मिलिताः भविष्यन्ति। पठन पाठन क्षेत्रे अपि शिक्षक प्राध्यापक पदे संस्कृत विषये नियुक्तिः भविष्यति। महोदय, अतः वयं पठितुं शक्नुमः सर्वसमस्या समाधाने संस्कृतं परमौषधम् इति कथित्वा अहं स्वच्छवाणीं विरामं। जयतु संस्कृतं, जयतु भारतम्। एका प्रतियोगिता अस्ति हास्यकणिका प्रतियोगिता। भवत्सु कस्य तत्र हास्यकणिका द्वे वक्तव्ये स्तः। तो भवत्सु यदि कश्चित् हास्यकणिकायाः सज्जां कृत्वा अत्र उपस्थिताः सन्ति चेत्, केचित् उपस्थिताः सन्ति चेत् वक्तुं शक्नुवन्ति। हस्तमुत्तोलयन्तु यदि कश्चित् अत्र उपस्थिताः सन्ति चेत्। द्वयोः प्रतियोगितयोः नाम अस्ति, ते प्रतिभागं न कुर्वन्तु। केचित् नूतनाः कुर्युः चेत् वयमपि सम्यक् अनुभवामः, सर्वेषां कृते अवसरः अपि लभ्यते। हास्यकणिका अस्तु। रूपचंद्र यादव, रूपचंद्र यादव, अन्येपि हस्तमुत्तोलयितुं शक्नुवन्ति। धन्यवाद महोदय। इति कोविड काले वार्तालापे प्रथम विनोद कणिका। पश्यवर्तात् पारं शालायाः विद्यार्थिनां नामानि सूची एवं भविष्यति, कृपया नामानि पश्यन्तु। सैनिटाइजर मिश्रा, लॉकडाउन गुप्ता, मास्क शुक्ला, ब्रुहान सक्सेना, करोना कपूर, मस्कन अली खान, आइसोलेशन भट्ट, जनता कर्फ्यू मोदी, क्वारंटाइन जोहार अस्तु। धन्यवादः। अन्ये सन्ति एव न? अन्यः कश्चित् हास्यकणिका प्रतियोगितायां प्रतिभागं कर्तुम् इच्छति चेत् नाम वक्तुं शक्नुवन्ति, हस्तमुत्तोलयितुं शक्नुवन्ति, किमपि। सुमन गोयल। यदि भवन्तः न श्राविष्यन्ति चेत् एकः एव किमस्ति, एकः अस्ति। देवदत्तस्य एकः पुत्रः, सः एव ज्येष्ठः, सः एव वरिष्ठः चेत् सः एव प्रथमः, सः एव द्वितीयः, सः एव तृतीयः। महोदय, सुमन गोयल महोदय, श्रावयतु। असतो मा सद्गमय तमसो मा ज्योतिर्गमय। हास्यकणिका। बेटा बोलता है कि माँ तू सो जा, मैं ज्योति से मिल के आता हूँ। मनोहर महोदय, मनोहर महोदय, मनोहर पटेरिया। आम महोदय, नमो नमः। हास्यकणिका न्यायाधीश अपराधी मध्ये अस्ति। न्यायाधीशः उक्तवान्, भो किं त्वं जानासि यदि असत्यं वदिष्यसि तर्हि कुत्र गमिष्यसि? अपराधी, आं श्रीमान् नरकं गमिष्यामि। तर्हि न्यायाधीशम् उक्तवान्, अथ चेत् सत्यं वदिष्यसि तर्हि? अपराधी कथयति, कारागारं गमिष्यामि श्रीमान्। धन्यवादः। उत्तमम्। इदानीम् एकां हास्यकणिकाम् अहमपि श्रावितुम् इच्छामि। तां श्रावित्वा वयं साक्षात्
निर्णायक महोदयं प्रति गच्छामः, किन्तु एकं हास्यकणिकाम् अहमपि श्रावयितुम् इच्छामि। बहुवारं श्रावितवती तदापि एकः पतिः आसीत्। पति-पत्न्योः युद्धं तु वयं जानीमः एव। तदापि सा पत्नी पृष्टवती पतिं, भो भवन्तः न जानन्ति, ये अविवाहिताः सन्ति ते स्वयमेव अनुभूतवन्तः न, किन्तु अन्येषां विषये तु जानन्ति एव। पत्नी उक्तवती, भो अहं श्रुतवती स्वर्गे अप्सरसः मिलन्ति। पति उक्तवान्, सत्यमस्ति, ये सम्यक् कार्यं कुर्वन्ति अवश्यमेव स्वर्गे अप्सरसः मिलन्ति वा? पति उक्तवान्, मिलन्ति। पत्नी उक्तवती, यदि पुरुषाः अप्सरसः प्राप्नुवन्ति चेत् महिलाः किं प्राप्नुवन्ति? पुरुषः उक्तवान्, अरे महिलाः तु वानरं प्राप्नुवन्ति, वानरम्। तदा महिला उक्तवती, एषा तु विडम्बना अस्ति। पुरुषाः अत्रापि अप्सरसः प्राप्नुवन्ति, तत्रापि अप्सरसः प्राप्नुवन्ति, महिला अत्रापि वानरं प्राप्नुवन्ति, तत्रापि वानरं प्राप्नुवन्ति। अस्तु, इदानीं ये अवगतवन्तः तेषां प्रतिक्रिया आगच्छेत्। अहं तु एवं नास्ति, मौनेन हास्यकणिकायाः आनन्दः तु न आगच्छति। भवन्तः अवगमिष्यति। अतः पुनः एकवारं श्रावयतु न गोपाल महोदयः। न विदुषी महोदय, विदुषी महोदय प्रतिपादितम्। आं भगिनी, अहं श्रावयितुम् इच्छामि। एक निमेषः। अहं श्रावयिष्यामि। अहं तेनालीराम धारावाहिकेन प्रेरिता आवाम् अद्यतनः हास्यकणिकां प्रदर्शयितुम् इच्छामः, यस्मिन् मातुः मौनव्रतम् अस्ति, तथा च केवलं तस्याः स्नुषा शारदा एव श्वश्रूषुः सांकेतिक भाषाम् अवगन्तुं समर्था अस्ति। गतसप्ताहे रक्षाबन्धनं पर्वः, तीजपर्वः च आसताम्, अतः एतयोः पर्वयोः कृते समर्पितः अस्ति एषा हास्यकणिका। अद्य प्रातः काले रामस्य पत्नी शारदा चायेन सह बहवः गुलिका आनीतवती। शारदा उक्तवती, चायेन सह एक काल्पोलं खादतु। रामः उक्तवान्, परन्तु मां तु ज्वरः नास्ति, किमर्थं दास्यति मह्यं गुलिका? शारदा उक्तवती, अहं न ददामि, माता निर्देशं दत्तवती। रामस्य कृते गुलिका नीत्वा तस्यै ददातु, अतः अहम् आनीतवती। तर्हि भवान् डायजीनं स्वीकरोतु। रामः उक्तवान्, मम अल्पित्तमपि नास्ति। शारदा, तर्हि भवान् पुदीनहरं स्वीकरोतु। रामः, मम उदरमपि सम्यक् अस्ति। भो शृणोतु शृणोतु, मम उदरमपि सम्यक् अस्ति। किमर्थं कदा पुदीनहरा, कदा डायजीनं, कदा काल्पोलं दास्यति? शारदा, भवतः हस्तयोः पादयोः च पीडामस्ति वा? अतः भवान् कॉम्बिफ्लेमं स्वीकरोतु। भवतः हस्तयोः पादयोः च पीडा सम्यक् भविष्यति। रामः, शृणोतु शृणोतु भो, अहं पूर्णरूपेण सम्यक् अस्मि। किमर्थं भवती मां विना कारणेन मात्रां ददाति? एतस्य नाम मम कृते आवश्यकी न सन्ति। परञ्च भ्राता, मम सार्धं तु कोऽपि नास्ति, मया सार्धं कोऽपि नास्ति, अतः अहं समाप्त भवति भ्राता। अर्धनिमिषः। तर्हि शारदा वदति, अस्तु
भवतः समीपे काचित् अपदेशः नास्ति तर्हि अद्य जन्माष्टमी पर्व अस्ति, अतः भवान् इदानीम् उत्थाय समस्त गृहस्य विभस्मीकरणं सम्मार्जनं च करोतु। रामः अहं न करिष्यामि, भवती किमपि न कर्तुं शक्नोति। भयभीता अभवत्। माता किमर्थं दण्डः दर्शयति? शारदा उक्तवती, माता वदति यत् रामः कार्यं न करिष्यति तर्हि अहं दण्डेन ताडिष्यामि। राम अहं करिष्यामि, अहं करिष्यामि, अहं करिष्यामि। धन्यवादः। नमो नमः। स्वाति देव। नमो नमः सर्वेभ्यो। अहम् अतीव लघु हास्यकणिकां श्रावयामि। एकदा प्रधानमन्त्री महोदय मोदी महोदयः उत्तर कोरियायाः प्रधानमन्त्रीं पृच्छति, भवतः नाम किम्? सः उत्तरं दास्यति, मम नाम किम्? धन्यवादः। उत्तमम्। विजय कुमारी महोदय। विजया कुमारी। मम नाम गीतम के लिए और भाषण के लिए दिया था, लेकिन मुझे श्रावितुमिच्छति श्रावयतु शीघ्रं, किन्तु एकनिमेषेषु। शिक्षणाय महोदय अहम् इदानीम् एकं हास्यकणिकां स्मरामि। यत् एकः ज्योतिषी अस्ति, एकः रुग्णः अस्ति, रोगी अस्ति। तर्हि सः गच्छति वैद्यं प्रति गच्छति। सः वदति यत् मम कर्णे किमपि भवति, तु वैद्यः अथवा ज्योतिषी यः कोऽपि अस्ति सः वदति भवतः तु कर्ण आभूषणं प्राप्स्यति। तर्हि सः उक्तवान् मम हस्ते अपि कण्डुकं भवति। तर्हि सः उक्तवान् हस्त आभूषणमपि प्राप्स्यामि प्राप्स्यति। तर्हि सः वदति मम तु पादौ अपि कण्डोलः भवति। तर्हि सः उक्तवान् पादाभूषणमपि प्राप्स्यति। तर्हि सः उक्तवान् मम कण्ठे अपि कण्डोलः भवति। तर्हि वैद्यः वदति यत् गच्छतु, अत्रतः गच्छतु। भवतः तु किम् अभवत्? भवतः तु रोगी अस्ति, किमपि न भवति। भवतः तु रोगी अस्ति, न तु कर्णाभूषणं न तु कण्ठाभूषणं प्राप्स्यति। वैद्यं प्रति गच्छतु, मम पार्श्वे आगतः, गच्छतु। तर्हि उत्तमम्। इदानीं हास्यकणिका नाम केवलं न्यूनरूपेण एव समाप्तिर् स्यात्। एकाम् अहं श्रावयामि। पतिपत्न्योः संवादः। एकवारम् एका पत्नी एकस्य महोदयस्य पत्नी उक्तवती, श्रेणु एषा दूरवाणी कार्यं न करोति, अन्यां क्रीणानि वा? तदा तस्याः पतिः वदति, किं भवती अपि तु कार्यं न करोषि? कदापि अहं किमपि उक्तवान् यत् अन्यां क्रीणानि? न्यून केवलं वाक्यद्वयमेव पर्याप्तं। चलतु। इदानीं सञ्चालिका महोदय। धन्यवादः। इदानीं भवती कॉमेडी नाइट्स विद कपिल तत्र एका अर्चना महोदया तथैव प्रयासम् अहं करोमि किम् हास्यकणिकायाः कृते।
अन्तिमा अस्ति पूर्वमेव बोधयामि अन्तिमा अस्ति अन्तिमा अस्ति केवलं प्रयासमेव भविष्यति। प्रस्तुते एका पति स्वपत्नीं वदति कि मम उरुकं स्त्री करोतु किन्तु उल्टी कृत्वा करोतु। पत्नी वदति अस्तु। सायंकाले पति आगतः बोला वदति कि अहं धारयामि त्वं मम उरुकं स्त्री कृतवती। पत्नी वदति न अहं न कृतवती। किमर्थं न कृतवती? उल्टी न आगतः अतः न कृतवती। उत्तमम्। धन्यवादः महोदय। अस्तु इदानीम् अहं निर्णायक महोदयाय निवेदयामि। अत्र प्रतिभागं गृहीतवन्तः अस्माकं ये प्रशिक्षकः तेषु प्रथमस्थानं प्राप्तवन्तः, ये द्वितीयस्थानं प्राप्तवन्तः अथवा तृतीयस्थानं प्राप्तवन्तः तेषां नामानि उद्घोषयन्तु इति। निर्णायक महोदय श्री महेंद्र मिश्र। अस्तु धन्यवादः। गंगा तरंगरमणीय जटा कलापम गौरी निरंतर विभूषितवाम भागम नारायण प्रियमनं गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं वाराणसीपुरपतिं भज विश्वनाथं। नमः सभापते। महत् सौभाग्यस्य विषयः अस्ति मम कृते यत् अहं तु संस्कृतस्य शिक्षार्थी एव अस्मि, परञ्च मम कृते अयम् अवसरः लब्धः। तर्हि सर्वेषां प्रशिक्षकाणां कृते भूरिशः कोटिशः धन्यवादान् वितरोमि अहम्। अत्र अहं दृष्टवान् छात्राः बहु सम्यक् रूपेण बहु उत्साहेन सोत्साहेन स्वकीयां प्रस्तुतिं दत्तवन्तः। महेंद्र महोदय आमाम् अभिवादनं भवति भवतः। नमो नमः नमो नमः। पश्यतु गिल्लू महोदयः अपि अस्ति। तो अत्र विविधाः प्रतियोगिताः अभवन्। अत्र न केवलं प्रतियोगितायां ये भागग्रहणं कृतवन्तः ते तो बहु सम्यक् रूपेण कृतवन्तः एव, परञ्च ये सरस्वती वन्दना संस्थानगीतिका कृतवन्तः, वाचिक स्वागतं कृतवन्तः अस्माकं विष्णु महोदयः, तेषां कृते अपि बहु धन्यवादाः। बहु शोभनं मंच संचालनं कुर्वती अस्ति अस्माकं भगिनी डॉक्टर श्वेता बरणवाल भगिनी, बहु सम्यक् रूपेण मंच संचालनं कृतवती। श्लोक प्रतियोगितायां 12 जनाः स्वकीयां प्रस्तुति प्रदत्तवन्तः। तेषु एवं तो नास्ति कश्चित् बहु सम्यक् अस्ति अथवा कश्चित् असम्यक् अस्ति, सर्वे बहु सम्यक् रूपेण बहु सम्यक् रीत्या स्वकीयां प्रस्तुतिं प्रदत्तवन्तः। तो मम कृते तत् बहु क्लिष्टम् अस्ति यत् कस्य नाम स्वीकरोमि कस्य नाम न स्वीकरोमि। तो श्लोक प्रतियोगिता मध्ये अग्रजानाम् आशीर्वचनेन मम अनुसारेण मधु भगिनी सर्वोत्तमः सम्यक् रूपेण श्लोक गायनं कृतवती। तो प्रथमा अस्ति मधु भगिनी। यत्र द्वितीय स्थानम् अस्ति तत्र जनत्रयम्। तेषु द्वितीय स्थाने अस्ति मोक्षदा, शिक्षानायकः पुनश्च शिवम महोदयः। अत्र तृतीये स्थाने विराजिताः सन्ति जनद्वयम्,
किरण भगिनी पुनश्च सुमन भगिनी। अत्र भवतां सर्वेषां कृते शुभकामनाः मङ्गलकामनाः। अग्रे अस्ति गीतगायन प्रतियोगिता। गीतगायन प्रतियोगितायाम् अत्र बहु सम्यक् रूपेण सुमधुर कण्ठेन गीतं प्रस्तुतवन्तः शिक्षार्थिनः। तेषु गीतानुसारेण यदि चिनुमः तर्हि हर्षदा भगिनी, मनीषा भगिनी, सुमन भगिनी, किरण यादवः। एतेषां यदि क्रमं वदामि अहं तर्हि प्रथमे स्थाने अस्ति किरण यादवः, द्वितीये स्थाने सुमन भगिनी, पुनश्च तृतीये स्थाने मनीषा। अधुना हर्षदा भगिन्याः अंकाः अपि समानमेव, तो एवं नास्ति सा विजेत्री नास्ति, सापि बहु सम्यक् रूपेण गीतवती। तो तृतीये स्थाने जनद्वयं मनीषा भगिनी पुनश्च हर्षदा भगिनी। तो भवतां सर्वेषां कृते अपि बहु शुभकामनाः। अग्रे अस्ति सर्वासां समस्यानां यत् सहायकी भवति, या सर्वासां भाषाणां जननी अस्ति, सा भाषा अस्ति संस्कृतं। तो संस्कृतस्य विषये शुद्धरूपेण उच्चारणं कृतवन्तः, पुनश्च स्वकीयां विचारान् अस्माकम् अभिसिञ्चनं कृतवन्तः। अत्र प्रस्तुतीनां 4 जनाः स्वकीयाः प्रस्तुतयः प्रदत्तवन्तः। तेषु दीपक महोदयस्य प्रस्तुति प्रथमे स्थाने, द्वितीये स्थाने अस्ति श्यामला भगिनी, पुनश्च तृतीये स्थाने विजया कुमारी। भवतां सर्वेषां कृते अपि हार्दं हार्दम् अभिनन्दनानि। अन्ते हास्यकणिका श्रावणीया आसीत्। तो यत् मया दृष्टं, हास्यकणिका नाम किं भवति, यदा हास्यकणिकां श्रावयामः तो यावती हास्यकणिका लघु भवति तावती एव उत्तमा भवति। हास्यकणिका नाम एतस्य आशयः एवं न भवति, एकं सारांशं वदामः। एकः राजा आसीत्, पुनश्च राजा विषये प्रारम्भं कुर्मः, अनन्तरं युद्धपर्यन्तं गच्छामः, एवं न भवति। साक्षात् राजा किम् उक्तवान्, रानी किम् उक्तवती, उभयोर्मध्ये यत् संवादः भवति, पति पत्नी मध्ये यत् संवादः भवति, सन्ता बन्ता मध्ये संवादः भवति, तदैव मुख्य हास्यकणिका। तो हास्यकणिका सम्यक् रूपेण श्रावितवन्तः, सर्वेषां हास्यकणिका सम्यक् आसीत्। अत्र प्रथमे स्थाने अस्ति रूपचन्द्र महोदयः, द्वितीये स्थाने अस्ति स्वाति भगिनी, पुनश्च तृतीये स्थाने अस्ति कुमुद भगिनी। अधुना सर्वे हास्यकणिकां श्रावितवन्तः, तर्हि मम दायित्वमपि अस्ति एकां हास्यकणिकाम् अहं श्रावयितुम् इच्छामि, यदा सञ्चालिका महोदयायाः। अस्तु, तर्हि मम तो प्रियमेव हास्यकणिका अस्ति, प्रिया एव। हाथी चीटी मध्ये यत् संवादः भवति, तो गजः अस्ति, एका पिपीलिका अस्ति, तो उभयोर्मध्ये मित्रता आसीत्। तो एकदा ते गतवत्यौ नदीतीरं स्नानार्थं तरणार्थं, परञ्च एवम् आसीत्, ते क्रमेण गच्छन्तौ पूर्वं किं भवति, पिपीलिका गच्छति, तरणं कृत्वा आगच्छति, अनन्तरं गजः गच्छति, सः अपि स्नानं कृत्वा आगच्छति। तत्र एकः गर्दभः आसीत्। गर्दभः पृच्छति अत्र तो मित्रता प्रचलति, एकाकी गत्वा किमर्थं स्नानं करोति। तर्हि पिपीलिका वदति यत् आवां समीपे एकमेव तरणपोशाकम् अस्ति, इत्युक्ते स्विम् सूट् एकमेव अस्ति, तदर्थं क्रमेण गच्छावः। अत्र हास्यकणिका सम्पादिता।
नमो नमः। धन्यवादाः यत् मम कृते अवसरः लब्धः। सादरम् अष्टरां प्रणमामि। भवान् प्रथम स्थानं प्राप्तं महोदय। पूर्वं तु ये प्रतियोगितायां प्रतिभागं कृतवन्तः स्थानं लब्धवन्तः तेभ्यः सर्वेभ्यः शुभकामनाः। एकं निवेदनम् आगतं वर्तते। मम पुत्रः अपि किमपि वदेत् संस्थानस्य सः समन्विका या अस्ति तया परतया तो अयं तु किमपि कर्तुं न शक्नोति, किन्तु ये स्थानं प्राप्तवन्तः तेषां कृते एकवारं थम्ब करिष्यति। थम्ब करोतु। पुनः इदानीं झगड़ा करोतु। झगड़ा इतोपि झगड़ा करोतु। तावत् राधा महोदय निवेदनम् आसीत् यत् एकवारं मम पुत्रः झगड़ा कुर्यात्। झगड़ां कृतवान्। अस्य इयमेव प्रतियोगिता आसीत्, झगड़ा करना। सः प्रथमं स्थानं लब्धवान्, यतोहि प्रतियोगी कश्चित् आसीत् एव न। शिवप्रताप महोदयस्य क्रमः आगतः। इदानीम् औपचारिकं धन्यवाद ज्ञापयितुं महोदयाय निवेदयामि। शिवप्रताप महोदय, मम ध्वनिः श्रूयते वा? आम्। हरि ओम्। ध्वनिः श्रूयते वा? वसुदेवसुतं देवं कंसचारूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। हरि ओम्। इदानीं श्रूयते वा? हरि ओम्। अन्येषां सर्वेषां माइक म्यूट भवेत्। पूर्वं तु अन्येषां सर्वेषां माइक म्यूट भवेत्। शिवप्रताप महोदय, भवतः ध्वनिः श्रूयते, भवान् वक्तुं शक्नोति। अस्तु, आमाम्। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां परतयाः प्रतियोगिता समाचर्यते। अत्र भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च। अत्र प्रत्यक्ष परोक्षरूपेण सहकारं कुर्वतेभ्यः ज्येष्ठेभ्यः प्रेरणादायकेभ्यः माननीय निदेशकेभ्यः धन्यवादान् विदनोमि। योजनायाः अस्याः प्रभारिणे श्री भगवान सिंह चौहानाय, प्रशिक्षण प्रमुखाय श्रीमान सुधिष्ठ मिश्र वर्याय हार्दं धन्यवादं विदनोमि। योजना समन्वयनः प्रशिक्षण समन्वयकेभ्यः श्रीमान धीरज मैथाणी महोदय, दिव्यरंजन महोदय, राधा शर्मा महोदय, एतेभ्यः धन्यवादं विदनोमि। सत्र समायोजकेभ्यः आत्मीय प्रशिक्षक बंधुभ्यः डॉक्टर श्वेता जी, गोपाल कृष्ण महोदय, विष्णु कुमार, हरिश्चंद्र एवं च निर्णायक रूपेण महेंद्र मिश्र महोदय अपि धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणम् आरभ्य ये सहभागितां कृतवतेभ्यः यथा प्रशांत, संध्या द्विवेदी, मधु मोशया, किरण यादव, शिखा नायक ये अपि कार्यक्रमः प्रस्तुतवन्तः, प्रथम द्वितीय तृतीय अस्त्रान् प्राप्तवन्तः, तेभ्यः हार्दं धन्यवादम् अत्र विज्ञापयामि। उपस्थितेभ्यः विद्वेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थेभ्यः अन्येभ्यः उपस्थितेभ्यः सामाजिक संस्कृतानुरागेभ्यः च हार्दं धन्यवादं विज्ञापयामि। सादरं सर्वेभ्यः तावत् पौनं पुण्येन धन्यवादान् वितनोमि। स्वकीयां वाचं स्थागयामि। सादरं नमस्काराः। नमस्कारः। अहं चिन्तितवती महिलानाम् एव जीवनं तत्र
संघर्षयुक्तं भवति। किन्तु अहं शिवप्रताप महोदयस्य जीवनं दृष्ट्वा तु अहं चिन्तयामि पुरुषाणामपि न्यूनं जीवने संघर्षं न्यूनं न भवति। पुरुषाः अपि संघर्षं कुर्वन्ति। अन्तिमा हास्यकणिका अस्ति। साधु साधु सम्यक्। इदानीं एतत् सत्रं समाप्तिं प्रति गच्छति। हे वाक्यमुक्त्वा शान्तिमन्त्रमाचरतु। संस्थानस्य प्रशिक्षक हरिश्चन्द्र महोदयाय निवेदयामि। हरिश्चन्द्र महोदय, ध्येयवाक्यमुक्त्वा शान्तिमन्त्रम् आचरतु। हरिश्चन्द्र महोदय, सम्भवतः महोदयः व्यस्तः अस्ति। इदानीं गणेश महोदयाय किमस्ति, क्षम्यतां, गोपालकृष्ण महोदयाय निवेदयामि। करोमि महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृत वाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गतिसारा, छल छल कल कल प्रवहतु दिशे दिशे पावन संस्कृति धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। इदानीं सत्रस्य अनन्तरं सूचनां प्रदातुं गोपालकृष्ण महोदयाय निवेदयामि। स्वस्तन कक्षायाः विषये सूचयतु कृपया। श्वः रविवासरः अस्ति। अस्माकं कक्षायाम् अवकाशः भविष्यति। सम्भवतः गोपालकृष्ण महोदयस्य कक्षा भविष्यति। अस्तु, धन्यवादः सर्वेभ्यः। नमो नमः। नमो नमो महोदय। सर्वेभ्यः नमो नमः। नमो नमः।